Sakina Mavita
पते सञ्चतुपते सन्नो मित्रः सम्वरुणः सन्नो भवतुजमा सन्न इन्द्रो बृहस्पतिः सन्नो विष्णुरुरमणः सन्नो पादः पवतात् सन्नस्तवत् सूर्यः सन्नः कार्यकृतदेवः प्रजन्यो अभिमरिखतु अहानि सम्भवन्तु नः सघुं रात्रेः प्रतिदीयतम् सन्न इन्द्राग्नि भवताम् ओभिः सन्न इन्द्र वरुणा राधाव्या सन्न इन्द्र भूवन पाचसातौ समिन्द्र सोम सुविधाय सञ्जोः सन्नो देवी रविष्टय आपो भवन्तु वेतरे सञ्जो रस्रवन्तु नः स्यो न पृथिवीनो भवान् क्षरा निवेशने चानः सर्म स्मृताः आपोश्चामयो भुवस्थान ऊर्जे ददातनामहे रणाय लोकः शिवतमो दशस्त्यभाजयते हनः उसतीरिव मातरः तस्मारङ्गमामवोच शिक्षया यजिन्वता आपो जनयता जनः यो शान्तिरन्तरिक्षकुं शान्तिः पृथिवी शान्तिरापः शान्तिरोगदयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेति भूतानि समीक्षन्तं मामृतस्याचुका सर्वाणि भूतानि समीक्षे मृतस्याचुका समीक्षामहे त्रिजिभ्या सञ्चोक्ते सन्तृषिजिभ्या सम्मा नमस्ते हरसे शोचिके नमस्ते अस्वचिके अन्यास्ते अस्मत्तवन्तु हेतयः पावकोऽस्मभ्यको शिवो भवा नमस्ते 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 भगवन्नस्तु जतः स्वाहा समीहसे चतो यतः समीहसे ततो नो अभयं कुरु सन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः सुमित्र्या न आपहो कदयः तस्मै सन्तु जोऽस्माद्दृष्टिजं च पयन्तु सवो देवता रुद्रा देवता द्या देवता मरुतो देवता पृथिवे देवा देवता बृहस्पतिर्देवतेन्द्रो देवता वरुणो देवता
శంకర మహా